सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं सप्तमस्कन्धः अथ त्रयोदशोऽध्यायः। नारद उवाच कल्पस्वेवं परिव्रज्य देहमात्रावशेषितः ग्रामैकरात्रविधिना निरपेक्षश्चरेर्महीं बिभ्रूयाद्यद्यसौ वासः कौपीनाच्चादनं परं त्यक्तं न दण्डलिङ्गाधेः अन्यत् किञ्चिद्धनापधि एक एव चरिद्भिक्षुः आत्मा रामो अनपाश्रयः सर्वभूतसुहृच्चान्तो नारायणपरायणः पश्येदात्मन्यदो विश्वं परे सदसतो व्यये आत्मानं च परं ब्रह्म सर्वत्र सदसन्मये सुप्तप्रबोधयो सन्धो आत्मनो गतिमात्मदृक् पश्यन् बन्धं च मोक्षं च मायामात्रं न वस्तुतः नाभिनन्देद् ध्रुवं मृत्युम् अध्रुवं वास्य जीवितं कालं परं प्रतीक्षेत भूतानां प्रभवाप्ययं नासच्चास्त्रेषु सज्जेत नोपजीवेत जीविकां वादवादां त्यजेत् तर्कान् पक्षं कञ्चन संश्रयेत् न शिष्यान् अनुबध्नीत ग्रन्थान् नैवाभ्यसेत् बहून् न व्याख्याम् उपयुञ्जीत नारम्भानारभेत् क्वचित् न यतेराश्रमः प्रायो धर्महेतुर्महात्मनः शान्तस्य समचित्तस्य बिभ्रूयाद्भूतवाद्यजेत् अव्यक्तलिङ्गो व्यक्तार्थो मनीष्युन्मत्तबालवत् कविर्मूकवधात्मानं सदृष्ट्या दर्शयेन्नृणाम् अत्राप्युदाहरन्तीमम् इतिहासं पुरातनं प्रह्लादस्य च संवादं मुनेराजगरस्य च तं शयानं धरोपस्थे कावेर्यां सह्यसानुनि रजस्वलैस्तनूदेशैः निगूढामलतेजसं ददर्श लोकान् विचरत् लोकतत्त्वविवित्सया वृतो मात्यैः कतिपयैः प्रह्लादो भगवत्प्रियः कर्मणाकृतिभिर्वाचा लिङ्गैर्वर्णाश्रमादिभिः न विदन्ति जनायं वै सोऽसाविति न वेति च तं नत्वाभ्यर्च्य विधिवत् पादयो शिरसा स्पृशन् विवित्सुरिधमप्राक्षीन् महाभागवतोऽसुरः बिभर्षिकायं पीवानं सोऽध्यमो भोगवान् यथा वित्तं चैवोद्यमवतां भोगो वित्तवतां इह भोगिनां खलु देहोऽयं पीवा भवति नान्यथा न ते शयानस्य निरुद्यमस्य ब्रह्मन्नुहार्तो यत एव भोगः अभोगिनोऽयं तव विप्रदेहः पीवा यतस्तद्वदनः क्षमं चेत् कविः कल्पो निपुणदृक् चित्रप्रियकतः समः लोकस्य कुर्वतः कर्म शेषे तद्वीक्षितापि वा। नारद उवाच स इत्थं दैत्यपतिना परिपृष्टो महामुनिः स्मयमानस्तमभ्याह तद्वाघमृतयन्त्रितः ब्राह्मण उवाच वेदे तमसुरश्रेष्ठ भवान्नन्वार्यसम्मतः ईहो परमयोर्नॄणां पदान्यध्यात्मचक्षुषां यस्य नारायणो देवो भगवान् हृद्गतः सदा भक्त्या केवलया ज्ञानं दुनोति ध्वान्तमर्कवत् अथापि ब्रूमहे प्रश्नान् तव राजन् यथा श्रुतम् संभावनीयो हि भवान् आत्मनः शुद्धिमिच्छतां
तृष्णया भववाहिन्या योगैः कामैरपूरया कर्माणि कार्यमानोऽहं नानायोनिषु योजितः यदृच्छया लोकमिमं प्रापितः कर्मभिर्भ्रमन् स्वर्गापवर्गयोर्द्वारं तिरश्चां पुनरस्य च अत्रापि दम्पतीनां च सुखायान्यापनुत्तये कर्माणि कुर्वतां दृष्ट्वा निवृत्तोऽस्मि विपर्ययं सुखमस्यात्मनो रूपं सर्वैहोपरतिस्तनुः मनः संस्पर्शजान् दृष्ट्वा भोगान् स्वप्स्यामि संविशन् इत्येतदात्मनः स्वार्थं सन्तं विस्मृत्य वै पुमान् विचित्रामसतिद्वैते घोरामाप्नोति संसृतिं जलं तदुद्भवैश्चन्नं हित्वाज्ञो जलकाम्यया मृगतृष्णाम् उपाधावेद् यतान्यत्रार्धदृक् स्वतः देहादिभिर्दैव तन्त्रैः आत्मनः सुखमीहतः दुःखाद्ययं चानीशस्य क्रियामोघाः कृताः आध्यात्मिकादिभिर्दुःखैः अविमुक्तस्य करिचित् मर्त्यस्य कृच्छ्रोपनतैः अर्थैर्कामैर्क्रियते किं पश्यामि धनिनां क्लेशं लुब्धानामजितात्मनां भयादलब्धनिद्राणां सर्वतोऽभिविशङ्किनां राजतश्चोरतः शत्रोः स्वजनात् पशुपक्षितः अर्तिभ्यः कालदस्वस्मान् नित्यं प्राणार्तवद्भयम् शोकमोहभयक्रोध रागक्लैभ्यश्रमादयः यन्मूलास्योर्नृणां जह्यात् स्पृहां प्राणार्तयोर्बुधः दुकारमहासर्पौ लोकेऽस्मिन्नो गुरुत्तमौ वैराग्यं परितोषं च प्राप्ताय चिक्षया वयं विरागः सर्वकामेभ्यः शिक्षितो मे मधुव्रतात् कृच्छ्राप्तं मधुवद्वित्तं हत्वाप्यन्यो हरेत् पतिम् अनीहः परितुष्टात्मा यदृच्छोपनतादहं नो चेच्छये भगवहानि महाहिरीव सत्त्ववान् क्वचिदल्पं क्वचिद्भूरि भुञ्जीन्नं स्वाध्वस्वादु वा क्वचिद्भूरि गुणोपेतं गुणहीनमुत क्वचिद् श्रद्धयोपाहृतं क्वापि कदाचिन्मानवर्जितं भुञ्जे भुक्त्वा तकस्मिंश्चित् दिवानक्तं यदृच्छया क्षौमं दुकूलमजिनं चीरं वल्कलमेव वा वसेन्यदपि सम्प्राप्तं दिष्टबुग्दुष्टधीरहं क्वचिच्छये धरोपस्थे दृढपर्णाश्मभस्मसु क्वचित् प्रासादपर्यङ्के कशिपो वा परेच्छया क्वचित् स्नातोऽनुलिप्ताङ्गः सुवासास्रग्न्यलङ्कृतः रते बाष्पैश्चरे क्वापि दिग्वासाग्रहवद्विभो नागं निन्देन च स्तौमि स्वभावविषमं जनं एतेषां श्रेयाशासि उतैकात्म्यं महात्मनि विकल्पं जुहुयाच्चित्तौ तां मनस्यर्थविभ्रमी मनोवैकारिके हुत्वा तन्मायायां जुहोत्यनो आत्मानुभूतौ तां मायां जुहुयात् सत्यदृङ्मुनिः ततो निरीहो विरमेत् स्वानुभूत्यात्मनि स्थितः स्वात्मवृत्तं मयेतं ते सुगुप्तमपि वर्णितं व्यपेतं लोकशास्त्राभ्यां भवान् हि भगवत्परः। नारद उवाच धर्मं पारमहंस्यं वै मुने श्रुत्वा सुरेश्वरः पूजयित्वा ततः प्रीत आमन्त्र्य प्रययो गृहम्। ॐ इति श्रीमद्भागवते महापुराणे
पारमहंस्यां संहितायां सप्तमस्कन्धे युधिष्ठिरनारदसंवादे यतिधर्मे त्रयोदशोऽध्यायः। ॐ नमो भगवते वासुदेवाय।